ध्यात्वा हृदयस्थं प्रणिपत्य मूर्धनापद्यञ्जलिर्वायुसुतो महात्मा ओंकारमुच्चार्य लोके देवमन्तशरीरे निहतं गुहायां रामं महात्मानं शक्तिमस्त्रमप्रमेयं पुष्पावते ब्रह्मैर्विराजन् भुवायितमानसहसन् त्वामेकमीशं पुराणं प्राणेश्वरं राममयनन्दयोगं नमामि सर्वान्तरसन्निविष्टं प्रचेतसं ब्रह्ममयं पवित्रं पश्यन्ति त्वां मुनयो ब्रह्मयोनिं दान्ताशान्ताविमलं रुक्मवरं ध्यात्वा यात्मजलं स्वशरीरे कविं परमं परं च त्वत्तः प्रसूता जगतः प्रसूति सर्वात्मदृष्टे परमानुभूतः अणोरणीयात् महतो महीयात् त्वामेव सर्वे प्रवदन्ति सन्तः हिरण्यगर्भो जगदन्तरात्मा त्वत्त्वज्ञातः पुरुषः पुराण साजायमानो भवता विसृष्टो यथा विधानं सकलं सन्दर्शय त्वत्तो वेदाः सकलाः सम्प्रवृत्ता त्वयैवान्ते संस्थितं ते लभन्ते पश्यामि मां जगतो हेतुभूतं नित्यं ते हृदये सन्निविष्टं त्वयि वेदं भावते ब्रह्मचक्रं मायावी त्वं जगदामेकनाथः नमामि त्वां शरणं सम्प्रपन्नं योगात्मानं चित्तवृत्तिं पश्यामि त्वां परमाकाशमध्ये नित्यं ते महिमानं स्मरामि सर्वात्मानं बहुधा सन्निविष्टं ब्रह्मानन्दमनुभूयानुभूय ओंकारस्ते वाचको मुक्तिबीजं त्वमक्षरौ प्रकृतौ गूढरूपं त्वं सत्यं प्रवदन्ति सन्तः स्वयं प्रभं भवतो यत्प्रकाशम् अस्तुवन्ति त्वां सततं सर्वदेवाः नमन्ति त्वां ऋषयः धीरदोषाः शान्तात्मानं सत्यसन्धं वरिष्ठं विशन्ति त्वां यतयो ब्रह्मनिष्ठाः एको देवस्त्वं करोषि यविश्वं त्वं पालयस्यखिलं विश्वरूपः त्वयिवासवे विजयं विन्दतीतं नमामि त्वां शरणं त्वां प्रपन्नं त्वामेकमाहु परमं जनामं प्राणं वहन्तं हरिमेकमीशम् इन्दं मृत्युमलं चेदिकारं दातारमादित्यमनेकरूपं त्वमक्षरं परमवेदितव्यं त्वमस्य विश्वस्य परमं निधानं त्वमव्ययः शाश्वतो धर्मगुप्ता सनातनस्त्वं पुरुषोत्तमोऽसि त्वमेव विष्णुश्चतुराननस्त्वं त्वमेव रुद्रो भगवान् ईशः त्वं विश्वनाथे प्रकृते प्रतिष्ठा सर्वेश्वरस्त्वं परमेश्वरोऽसि त्वामेकमाहु पुरुषं पुराणम् आदित्यवरं तमसः परस्तात् चिन्मात्रविगतं अचिन्त्यरूपमहं ब्रह्मशून्यं प्रकृतिर्निर्गुणं च यदन्तरा सर्वमिदं विभाति यदव्ययं निर्मलमेकरूपं किमप्यचिन्तं तरूपमेकं यदन्तरायत प्रीतिभाति तत्त्वं योगीश्वरमरूपानन्दशक्तिं परायणं ब्रह्म
सेनाधिपते प्रसीद त्वत्पादपद्मे स्मरादशेषं संसारबीजं विलयं प्रयान्ति मनोनियम्यं परिहाय मायं प्रसाद्य वेगेकरं भवन्तं नमोऽस्तु रामाय भवोद्भवाय कालाय सर्वेकहाय तुभ्यं नमोऽस्तु